भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यमाक्षभिः यत्रः स्थिरैरङ्गे सुष्ठुवासास्तनूभिः वैष्णवदेवा हितमेदायो स्वस्ति न इन्द्रो वृद्धस्य वा स्वस्ति न पूषा विश्ववेदः स्वस्ति नास्तक्षुर्वरिष्ठनिभिः स्वस्ति नो बृहस्पतिः ददातु ओम शांति शांति शांति। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव कर्तासि त्वमेव धर्तासि त्वमेव हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षात् आत्मनित्यं मृतं वच्मि सत्यं वच्मि अवत्मोक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवाञ्छामि मोक्षिषाम् अवपश्चात् अवपुरस्तात् उत्तरात् अवदक्षिणात् अवचोरात् अवधारात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयस्तं चिन्मया त्वमानन्दमस्तं ब्रह्ममया त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयं विज्ञानमयसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्तत्तिष्ठति सर्वं जगदिदं त्रैलयमेषति सर्वं जगदिदं त्रैवृत्यति त्वं भूमिरापो नलो नीलो नभः तम चत्वारि वाक्पदानि तम गुणत्रयातीतः तम अवस्थत्रयातीतः तम देहत्रयातीतः तम कालत्रयातीतः त्वं मूलाधारस्थितोऽसितं त्वं शक्तित्रयात्मकः त्वं योगोदयान्ति नित्यं ब्रह्मत्वं विष्णुत्वं रुद्रत्वं इन्द्रत्वं अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्मगुरोः स्वरं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरमनुस्वारवर्तकाग्निमूलस्थं तारुरुद्रम् एतत्त्वं स्वरूपं गकारोपरूपम् अकारो मध्यरूपम् अनुस्वार अच्यन्तरूपं बिन्दुत्तरूपं नादसन्तानं सहिता सन्धि सा गणेश विद्या गणेश निश्चित गायत्री चंद्र गणपति देवता ओम गम गणपति नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरास्तं पाशमांशधारं प्रवृत्तमस्ते विग्रहाणामुष्टदेवं रक्तं लवणोदरं शिल्पकर्णकं रक्तवास्तं रक्तगन्धां युक्तां रक्तपुष्पे सुपूजितं भक्तानुकम्पितं देवं चतुर्कारणमच्युतम् आविर्भूतं चतुष्टुष्टैः प्रत्येकपुरुषात् एवं ध्यायन्ति यो नित्यं सैरोगं योगिनवरा नमो व्रतपदे नमो गणपते नमो ब्रह्मपदे नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवर्धमूर्ते नमो नमः एकचतुर्शीर्षं योगिते सब्रह्मपूजाय कर्ते ससर्विघ्नकमदते सर्वदा सुखमिदते स पंचमहापापात् प्रमुच्यते साय मध्याह्नो दिवसं कृतं पापं नश्यति प्रातरव्यानो रात्रं कृतं पापं नश्यति सायं व्रतप्रयं जन्मापापो भवति सर्वत्र अभियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विदति पितमतर्वशीर्षं वशिष्ठनदेयं यो यदि मोहदास्य स पापी अन्वोति सहस्रावर्धनात् यज्ञं काममदिते तं तमनेन साधयेदानेन गणपतिमभिषिच्यते स्ववाग्मी भवति चतुर्थं संयुक्ते सविद्यावान् भवति विद्यामतमनवाक्यं ब्रह्मज्ञावान् विद्या न विवेति कदाचिनिति यो दुर्वां पुरेति स वैष्णवोपो भवति यो नाजयति स ईशवन् भवति स मेधावान् भवति यो मोदकशास्त्रेण यजति स वाञ्छितफलमाप्नोति यस्यान्ते समृद्धिर्यजति स सर्वं लभते स सर्वं भवति अष्टौ ब्राह्मणान् सौम्यग्रहस्य सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यं प्रथमा सन्निधौ आदत्त सिद्धमतो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते इति उपनिषत्। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यमाक्षभिः यत्रः स्थिरैरङ्गैस्तुष्टुवासास्तनूभिः वैष्णवदेवा हितमेदाय ओम शांति शांति शांति। गणपति अथर्वशीर्षं समाप्तम। सूर्यवर्णिका गणेश जी का मंदिर में है। मैं सूर्य चंद्र बोल रहा हूँ, मंदिर तेलंगाना, नागपुर, महाराष्ट्र, भारत देश में। बोलो गजानन महाराज की जय।